पदामपहर्तारम् दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् रामाय रामचन्द्राय रामभद्राय वेधसे रघुनाधाय नाधाय सीताय पतये नमः रामो राजमणिः सदा विजयते रामं रमेशो भजे रामेणाभिहता रामाय रामायत्तस्मै नमः रामान्नास्ति परायणम् परतरं रामस्य स्मृहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर श्रीराघवाय नमः श्रीदशरथात्मजाय नमः श्रीकौसल्येयाय नमः श्रीविश्वामित्रप्रियाय नमः श्रीमखत्राताय नमः श्रीसौमित्रिवत्सलाय नमः श्रीविद्यानिधये नमः श्रीभरतवन्दिताय नमः श्रीदिव्यायुधाय नमः श्रीभग्नेशकार्मुकाय नमः श्रीसीतापतये नमः नमः श्रीजामदग्न्यजितेीखरध्वंसिने नमः श्री जाम्बवदाश्रयाय नमः श्रीसुग्रीवेशाय श्रीहनुमत्प्रभवे नमः श्री रघुत्तमाय नमः श्री श्री नमः नमः सेतुकृते श्री दशमुखान्तकाय नमः श्रीविभीषणश्रीदायिने नमः दासी दासीगणैरनुगता जननी तव नूनं प्रबोधयितुमेत्य मुखेन्दुशोभां पश्यन्त्यतिष्ठदिवकोसलराजपुत्री कोदण्डरामभगवं स्तव सुप्रभातम् धर्मो गतः परमशान्तियुतं प्रजाना चेतोभि वाञ्छति पुनर्ननु राम राज्यं सम्प्रति दयामय कोदण्डराम भगवं स्तव सुप्रभातम् सत्सङ्गतिं कुरु हरिं शरण्यम् श्रीराघवम् मरकतोपलकान्तिमन्तम् सीतासमेतमनिशं धृतचापबाणं सुग्रीवलक्ष्मणविभीषण सेविताङ्घ्रिम् भवभयहरमेकम् భానుకో ప్రకాశం కరధృతరచాపం కాళమేఘావం కనకరుచిరవస్ రత్నవక్తుండలాఢ్యాం కమల విశద సానుజం రామ दासीगणैरनुगता जननी तवीयं नूनं प्रबोधयितुमेत्य मुखेन्दुशोभां पश्यन्त्यतिष्ठदिवकोसलराजपुत्री कोदण्डरामभगवं स्तव सुप्रभातम् धर्मो गतः परमशान्तियुतं प्रजाना चेतोभि वाञ्छति पुनर्ननु राम राज्यम् उत्ताय सम्प्रति दयामय कोदण्डराम भगवम् स्तव सुप्रभातम् सत्सङ्गतिं कुरु हरिं शरण्यं श्रीराघवं मरकतोपलकान्तिमन्तं सीतासमेतमनिशं धृतचापबाणं सुग्रीवलक्ष्मणविभीषण सेविताङ्घ्रिं भवभयहरमेकम् నుకోటి ప్రకాశం కరధృతరచాపం కాళమేఘావం కనకరుచిరవస్ రత్నవక్తుండలాఢ్యాం కమల విశద సానుజం రామమీడే